पापोत्पातविमोचनाय रुचिरैश्वर्याय मृत्युञ्जया स्तोत्रध्याननतिप्रदक्षिणसपर्या लोकनाकर्णने जिह्वाचित्तशिरोङ्घ्रिहस्तनयन श्रोत्रैरहं प्रार्थितो मामज्ञापय तन्निरूपय मुहुर्मामेव मामेव च। गाम्भीर्यं परिखापदं गणधृतिः प्राकारबुद्ध्यद्गुणा स्तोमश्चाप्तबलं घनेन्द्रियचयो द्वाराणि देहे स्थितः विद्यावस्तु समृद्धिरित्यखिल सामग्री समेते सदा दुर्गातिप्रियदेव मामकमनो दुर्गे निवासं कुरु। मा गच्छत्वमितस्ततो गिरिशभो मय्येव वासं कुरु। स्वामिन् आदिकिरातमामकमनः कान्तारसीमान्तरे वर्तन्ते बहुशो मृगामदजुषो मात्सर्यमोहादया स्तान् हत्वा मृगया विनोदरुचिता लाभं च सम्प्राप्स्यसि। करलग्नमृगकरीन्द्रभङ्गो घनशार्दूलविकण्डनोस्त जन्तुः गिरिशो विषादकृतिश्च चेतः कुहरे पञ्चमुखोऽस्ति मे कुतोभिः। छन्दःशाकिशिकान्वितैर्द्विजवरैः संसेविते शाश्वते सौख्यापाधिनिखेदभेदिनि सुधा सार्हि फलैर्दीपिते चेतः पक्षिशिखामने त्यजवृता सञ्चारमन्येरलं नित्यं शङ्करपादपद्मयुगलि नीडे विहारं कुरु। आकीर्णेन खराजिकान्तिविभवै रुद्ध्यः सुधा वैभवैः आदौ तेऽपि च पद्मरागललिते हंसव्रजैराश्रिते नित्यं भक्तिवधूघनैश्च रहसि स्वेच्छाविहारं कुरु। स्थित्वा मानसराजहंसगिरिजा नाथङ्घ्रिसौधान्तरे शम्भुध्यानवसन्तसङ्गिनि हृदा रामेघजीर्णच्छदाः स्रस्ता भक्तिलताच्छटा विलसिता पुण्यप्रवालश्रिताः दीप्यन्ते गुणकूरकाजपवचः पुष्पाश्च सद्वासना ज्ञानानन्दसुधामरन्दलहरि संपित्फलाभ्युन्नतिः नित्यानन्दरसालयं सुरमुनि स्वान्ताम्बुजाताश्रयं स्वच्छं सद्भिजसेवितं कलुष हृत्सद्भासनाविष्कृतं शम्भुध्यानसरोवरं व्रज मनोहंसावतं सस्थिरं किं क्षुद्राश्रयपल्वलभ्रमण सञ्जातश्रमं प्राप्स्यसि। आनन्दामृतपूरिताहरपदाम्बोजाल वालोध्यता स्थैर्योपघ्नमुपेत्य भक्तिलतिका शाखोपशाखान्विता उच्चैर्मानसकायमानपटलि माक्रम्य निष्कल्मषा नित्याभीष्टफलप्रदा भवतु मे सत्कर्म संवर्धिता। सन्ध्यारम्भविजृम्भितं श्रुतिशिर स्थानान्तराधिष्ठितं सप्रेम भ्रमराभिराम मसकृत्सद्भासनाशोभितं भोगेन्द्राभरणं समस्तसुमनः पूज्यं गुणाविष्कृतं सेवे श्रीगिरिमल्लिकार्जुनमहालिङ्गं शिवालिङ्गितम्।